श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृति। मानातीतप्रतितविभवां मङ्गलं मङ्गलानां वक्षपीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिमा प्रार्थिनीनां प्रजानां श्रेयो मूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। आविर्भावकलशजलधा वध्वरेवापि यस्याः स्थानं यस्या सरसिजवनं विष्णुवक्षस्थलं वा भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा स्तोकप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वम्। स्तोतव्यत्वं दिशति भवति देहिभिस्तूयमाना तामेव त्वाम् अनितरगति स्तोतुमाशंसमानः। सिद्धारम्भः सकलभुवन श्लाघनीयो भवेयम् सेवापेक्षा तव चरणयोर्श्रेयसे कस्य न स्यात्। यत्सङ्कल्पाद्भवति कमले यत्र देहिन्यमीषां जन्मस्तेम प्रलयरचना जङ्गमा जङ्गमानां तत्कल्याणं किमपि यमिनाम् एकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्खम्। निष्प्रत्यूह प्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चेत् अनवधिगुणं त्वमन्योन्यलक्ष्यम्। शेषच्चित्तं विमलमनसां मौलयश्च श्रुतीनां सम्पद्यन्ते विहरणविधौ यस्य शय्या विशेषाः। उद्देश्यत्वं जननि भजतोर्उज्झितोपाधिगन्धं प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात् पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमानो नावच्छेदं भजति महिमा नर्तयन्मानसं नः। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धं मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं विश्वाधीश प्रणयिनि सदा विभ्रमद्यूतवृत्तौ ब्रह्मेशाध्या ददति युवयोरक्षचारप्रचारम्। अस्येषाना त्वमसि जगतः संश्रयन्ती मुकुन्दं लक्ष्मी पद्मा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान् एवमावर्तयन्तो नावर्तन्ते तुरितपवनप्रेरिते जन्मचक्रे। त्वामेवाहु कतिचिदपरे त्वत्प्रियं लोकनाथं किं तैरन्तः कलहमलिनैर्किञ्चिदुत्तीर्यमग्नैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दम्पती दैवतं नः। आपन्नार्तिप्रशमनविधौ भक्तदीक्षस्य विष्णोः आचक्युस्त्वां प्रियसहचरी मैकमत्योपपन्नां प्रातुर्भावैरपि समतनो प्राद्वमन्वीयसे त्वं दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः।
धत्ते शोभां हरिमरकते तावकी मूर्तिराध्या तन्वी तुङ्गस्तनभरनता तप्तजाम्बूनदाभा यस्यां गच्छन् उदयविलयैर्नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्ब्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः अग्रे भर्तुः सरसिजमये भद्रपीते निषन्नाम् अम्बोराशेरधिगतसुधा सम्प्लवादुत्थितां त्वाम् पुष्पासारस्तगितभुवनैर्पुष्कलावर्तकाद्यैः क्लिप्तारम्भा कनककलशैरभ्यषिञ्चन् गजेन्द्राः आलोक्य त्वाम् अमृतसहजे विष्णुवक्षस्थलस्थाम् शापाक्रान्ता शरणमगमन् सावरोधा सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमितं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति त्राणव्रतिभिरमृता सारनीलाम्बुवाहैः अम्बोजानामुशसि मिशताम् अन्तरङ्गैरपाङ्गैः यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्याम् अहमहमिकां तन्वते सम्पदोगाः योगारम्भध्वरितमनसो युष्मदैकान्त्ययुक्तम् धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायां तेषां भूमेर्धनपतिगृहात् अम्बरादम्बुधेर्वा धारानिध्यान् अधिकमधिकं वाञ्छितानां वसूनां श्रेयस्कामा कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसः सामरस्मेरपार्श्वाः श्लाघा शब्दश्रवणमुदिता श्रग्विनः सञ्चरन्ति ऊरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाध्यामविद्याम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयां ते जाता काङ्क्षा जननि युवयोरेकसेवाधिकारे मायालीडं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनबलं वैदिकं धर्मसेतुम् सेवे देवी त्रिदश महिला मौलिमालार्चितं ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्नीशन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः सानुप्रासप्रकटितदयैर्सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः धर्मे तापत्रयविरचिते गाढदप्तं क्षणं माम् आकिञ्चन्यक्लपितमनकैरार्त्रयेता कटाक्षैः सम्पद्यन्ते भवभयतमी बाणवस्त्वत्प्रसादात्
स्यात् भावा सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वाम् अहमिह यतः शीतलो दारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् माता देवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि कल्याणानाम् अविकलनिधि कापि कारुण्यसीमा नित्या मोदा निगमवचसां मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः कल्याणानाम् अविकलनिधि कापि कारुण्यसीमा नित्या मोदा निगमवचसां मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयाया स्तोत्रमेतत् पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलयाया स्तोत्रमेतत् पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः श्रीमते निगमान्तमहादेशिकाय नमः।